नमो नमो
नमस्समानाय निर्याविनाद्याविदीना भजे नमो नमः कृपाय निशङ्किने सेनानामपतये नमो नमो निशङ्किन विशुद्धिमते तस्करानामपतये नमो नमो वञ्चते परिवञ्चते सायूनामपतये नमो नमो निचेदवे परिचरायारण्यानामपतये नमो नमः सुखाविद्योजितागं सद्यो पुष्टतां पतये नमो नमो श्रीमद्यो नक्तं शरद्यभ्रकृन्तानां पतये नमो नमो श्रीशिलेदीशराय कुलुञ्चानां पतये नमो नम विषुमद्यो धन्वानित्यश्च वो नमो नमः धन्वानेभ्यप्रतिददानेभ्यश्च वो नमो नमायच्छप्यो विषुदभ्यश्च वो नमो नमो सत्यो विद्यभ्यश्च वो नमो नमाशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्यो चारभ्यश्च वो नमो नमस्तिष्ठभ्यो नावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः ृक्षेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपदिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमो नमो हरिभ्यो रथेभ्यश्च वो नमो नमो रथपदिभ्यश्च वो नमो नमः सेनाभ्यसेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो विशालेभ्यश्च वो नमो नमः यशुकृद्भ्यो धन्वतेभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च वसुपतये च नमो नीलग्रीवाय च शुचिकण्ठाय च नमः कपर्दिने च व्युत्सगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिरिगिष्टाय च नमो नीदुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वक्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्रियाय च प्रथमाय च नमः आसवेशाधिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्वाय च वस्वन्द्याय च नमः सोमस्याय च दिव्याय च नमो शेषाय च कनिष्ठाय च नमः पूर्वजाय च भरजाय च नमो मध्यमाय च वदन्वाय च नमो जगन्याय च मुद्रियाय च नमः सोम्याय च परिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कन्याय च नमः श्लोक्याय च अवसाजाय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रविश्रवाय च नमः आशुषेणाय च आशुरताय च नमः शूराय चावृन्दते च नमो वर्दिने च वरूदिने च नमो बिम्बिने च कवचिने च नमः श्रुताय च सुतसेनाय च नमो नन्दव्याय च अरण्याय च नमो वृष्णवे च प्रमुषाय च नमो दूताय च प्रदिताय च नमो निषङ्गिने च सुधिमते च नमः शीक्षेशवे चायुरिने च नमः स्वायुराय च सुकन्मने च नमः स्तुत्याय च पद्याय च नमः कार्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो गाध्याय च वैशन्ताय च नमः कोप्याय चावत्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो आद्याय
namo agre vadaya sadure vadaya sa namo andre sahaniyase sa namo vishnebhyo adideshebhyo namah saraya namah shambhave tamayobhave sa namah shankaraya samayaskaraya sa namah shivaya sa shivataraya sa namah stithyaya chaturyaya sa namah padaya sa bhagyaya sa namah pradaranaya chotaranaya sa namah vadaya sa lavyaya sa namah shasthyaya sa penyaya sa namah sivatyaya sa pravatyaya sa namalinyaya sa pravatyaya sa namah trivamshiraya sa charanaya sa namah prapadhine sa mulasthaye sa namo vartyaya sa dhridhyaya sa namah stalpyaya sa gedhyaya sa namah kaapyaya sa namahishtaya sa namo hrudayaya sa niveshyaya sa namah paagumsadhyaya sa rasasyaya sa namah shushyaya sa haridhyaya sa namo lokhyaya sa lakhyaya sa namah uhundhyaya sa sunyaya sa namah tarnyaya sa parnasadhyaya sa namo aguramanaya sa vidnate sa namah akitate sa prakitate sa namo akirike pyo devana tumhrudaye pyo namo vikshinate pyo namo vichinvate pyo namah nirvate pyo namah nirvate pyo Rābhe-nanta-sasva-veta-vidran-nila-lohita Esham-purusha-nāk-esham-vajo-nāk-māve-mā-romo-esham-kriñca-nāk-mavad Jyāve-rudra-shivātano-shivā-viśvā-veśati Shivā-rudra-sa-veśati-vayāno-vrata-jīvase Imāgam-rudra-yata-vase-kapardine Sharitvīnāya pravarāvahe matim Yadānashyama-shatvipate sa-kushpate Vishvam-pushtam-grāme asminnanāturam Rudāgo-rudro-tano-mayaskrutik-sharitvīnāya namasāmihe mate Yachanta-yosya-manurāya-je-pitāta-dashyama-tava-rudra-pranītau Māno-mahāta-putamāno-arbhagam-māno-ukshanta-putamāno-shitam